लक्ष्मण के साथ राम तो गया, बहुत कुछ अच्छा हुआ था। अतः कौशिकः तत्र दशरथस्य समीपम् आगत्य याचनां कृतवान्, तव ज्येष्ठपुत्रं मह्यं देहि इति। सा कथा तेजसां ही न वयस्समेक्ष्यते। पराक्रम का, शौर्य का कोई उम्र नहीं होता है, वो छोटा बच्चा ही क्यों ना हो, वो साहसी है तो बड़े से बड़े काम को भी हासिल कर सकता है। मतलब अतः श्री रामचंद्र भी वैसा था, बहुत बड़े पराक्रमी राजा। अतः अत्र पश्यन्तु प्रतिपादमपि र न र लग र इति मध्य गुरुः, क्षम्यतां मध्य लघुः, न इति पूर्ण लघुः, र इति मध्य लघुः, एवं ल इति लघुवर्णः, गु इति गुरुवर्णः। एवं तत्र क्रमेण राम मध्वर विघात शान्तये काकपक्षधरमेत्यगात्र एतत् अत्यन्तं शोभनं वृत्तं भवन्तः अभ्यासं कर्तुं शक्नुवन्ति। रथोत्थता इति बहु लघु वृत्तम्। एतद् वृत्तं प्रायशः लघुवर्णाः अपि गुरुवर्णाः अपि, नाम लघु गुरुवर्ण घटितम् एतद् वृत्तं भवति। पूर्वमहं स्रग्धरावृत्तम् उक्तवान्, स्रग्धरावृत्तं तु गुरुबहुलं वृत्तं, तत्र गुरुवर्णाः अधिकतया भवन्ति। तत् एवं अस्मिन् वृत्ते भवतां कोऽपि संशयः नास्ति। वियोगिनी अनन्तरं वियोगिनी वृत्तं। वियोगिनी नाम पति से वियुक्त विरहिणी जो नारी है उसे हम वियोगिनी बोलते हैं। वियोगिनी वृत्तं प्रायशः करुण रसस्य, विप्रलम्भ श्रृंगारस्य एवं शांत रसस्य, नाम सुकुमार रसानां वर्णनार्थं, सुकुमार भावानां वर्णनार्थं अयं नाम एतत् वृत्तं प्रयुज्यते। तत्र एतत् वृत्तं वर्तते अर्धसमवृत्तं। नाम छन्दशास्त्रे त्रिप्रकारकाणि त्रिविधानि वृत्तानि सन्ति। किं? समवृत्तानि, अर्धसमवृत्तानि, विषमवृत्तानि इति। तत्र एतत् वृत्तं नाम वियोगिनी इति एतत् वृत्तं तु अर्धसमवृत्तं भवति। नाम प्रथम तृतीय पादद्वयं समानं भवति, द्वितीय चतुर्थ पादद्वयं समानं भवति। एतत् किञ्चित् जागरूकतया ज्ञातव्यं। तत्र पश्यन्तु, समे पादद्वये, समे पादद्वये नाम 2 and 4, तत् पादद्वये स स जग इति तत्र गणाः, नाम विषमे ससज गुरुस्समे सफरालोथ गुरुर्वियोगिनी इति तस्य लक्षणम्। तद् भवन्तः धारयितुं शक्नुवन्ति। तत्र पश्यन्तु, समाने पादद्वये नाम द्वितीय पादे चतुर्थ पादे स स जग, स इति अन्त्यगुरुः सगणः, एवं जगणः। जगणः नाम कः भवति भो? मध्यगुरुः नाम भवताम् अभ्यासः इतोपि सम्यक् स्यात्। तत्र बहु कन्फ्यूजन् भवति भो अभ्यासकाले। यदा पाण्डित्यम् आयाति तदा कापि संशीतिः न। अतः समानपादद्वये स स जग इति गणाः भवन्ति। स स ज इति त्र्यक्षराः गणाः, ग इति गुरुवर्णसूचकः। एवं तत्र विषमे, विषमे नाम प्रथम पादे द्वितीय तृतीय पादे च स भ र ल ग, स इति अन्त्यगुरुः, भ इति आदिगुरुः, र इति मध्यलघुः, एवं ल इति लघुवर्णसूचकः, ग इति गुरुवर्णसूचकः। एवं अत्र यतिस्थानं पादान्तमेव। अस्य एतदपि वृत्तं लघुवृत्तम् इति कारणात् तत्र पादान्तमेव यतिस्थानं भवति। तत्र कुमारसम्भव महाकाव्यस्य चतुर्थ सर्गः, भगवान् शङ्करः मन्मथस्य संहारं कृतवान् अत्यन्तं लीलया, अत्यन्तं विना विचारेण। नाम सः तस्य शङ्करः तपः कुर्वन् आसीत्, सः
रुद्रः भवति। रुद्रः नाम रोदयति जगत् समस्त नाम यदि पापाचरणं कुर्वन्ति चेत् तेषाम् अवश्यं रोदनम् उत्पादयति, रुलाता है। रुद्र का लक्षण ही रुलाने वाला है। बेचारा कामदेव, भगवान शंकर तपस्या कर रहा था, बीच में आके आड़ंगा डाल दिया। पुष्पपान का प्रयोग करने का दुस्साहस या दुष्ट कार्य करने लगा। तो भगवान शंकर तीसरा नेत्र को खोला। खोलने के वो नेत्र तो क्या शीतलता या चंद्र कांति को प्रसारित करने वाला नेत्र नहीं है। वो नेत्र किसका है? अग्नि का नेत्र है, अग्नि नेत्रम नाम उद्घाटन समनंतरमेव ततः अग्निदेवः आगतः भस्मावशेषं मदनं चकार। एक ही सेकंड तक, एक ही क्षण भी नहीं हुआ, वो भस्म का एक छोटा सा कूड़ा बन गया। अतः भस्म राशिभूतं स्वकीयं पतिं दृष्ट्वा तत्र रति देवी अत्यंतं दुःखायिता जाता। तस्याः स्थितिम् अस्मिन् श्लोके वर्णयति। नाम सा पतिवियुक्ता जाता खलु। अधुना रति देवी पतिवियुक्ता वा पतिसहिता वा? अतः पतिवियुक्तायाः रति देव्याः दुःखं वर्णयितुं चतुर्थ सर्गे किं वृत्तं स्वीकृतवान् अस्ति महाकविः कालिदासः? योगिनी वृत्तं, तत्र सखरा वृत्तं न स्वीकृतवान्, अथवा रथोत्थता अथवा अन्य वृत्तं न स्वीकृतवान्। योगिनी, that's the suitable नाम वियुक्तायाः रतिदेव्याः वर्णनं कर्तुं योगिनी वृत्तमेव युक्तम्, अतः तदेव स्वीकृतम्। अथ मोह परायणा सती विवशा कामवधूर्विबोधिता विधिना प्रतिपादयिष्यता नववैधव्यमसख्य वेदनम् इति तत्र वर्तते। तत्र पश्यन्तु, प्रथम नाम किं द्वितीयपादे चतुर्थपादे च नाम समे पादद्वये स ज ग क्रमेण वर्तन्ते वा विवशा तत्र पश्यन्तु भो, स जग अथमो हपरा यना सति। तत्र भवन्तः गणाविभागं कुर्वन्तु, यथा निर्दिष्टं तत्र गणाः समुत्पतन्ति। आप उसका थोड़ा समन्वय करने का मतलब श्लोकस्य मतलब वस्तुतः तत्र कश्चन ओके, तत्र किञ्चित् व्यत्यासः जातः भो, भवन्तः समे नाम द्वितीयपादे तृतीयपादे सभरलग इति गणाः भवन्ति। अत्र किञ्चित् मिस्टेक् जातः, अहं क्षमामपि याचे। वस्तुतः मम एतत् विषमे नाम प्रथमपादे तृतीयपादे च स जग इति एवं वर्णाः भवन्ति। पश्यन्तु, अथमो हपरा यना स भवन्तः स्वयं लिखन्तु भो, संशोधनं तत्र न भवेत्। भवन्तः स्वयं लिखन्तु। तत्र विषमे पादद्वये सभरलग, विषमे पादद्वये स जग इति। समे पादद्वये सभरलग विषमे पादद्वये स जग, मतलब ऐसा करना। हाँ, उल्टा होने से आपको मतलब जोड़ने का काम कीजिए आप। हाँ, ओके, संप्रत्यवगतम्। अतः
परस्पर भाषणं कृपया मा कुर्वन्तु नाम ओके। श्लोकस्य भावार्थ, श्लोक का भाव यह है कि पति को अपनी आंखों के सामने ही भस्म राशीभूत होना देखकर सती पतिव्रता शिरोमणि रति देवी मूर्छित हो गई। सामने पतिदेव को मृत देखकर कोई पत्नी, वो भी पतिव्रता, क्या ऐसा ही आनंदित हो सकती है? मूर्छित हो गए, तुरंत ही मूर्छा को प्राप्त कर ली। सा बहुत समय तक मूर्छा में ही रही, बहुत समय तक, क्योंकि वो बहुत ही गाढ़ मूर्छा थी। तो उसके बाद तो कुछ समय के बाद वो खुद ही उठी, उठकर सामने भस्म राशीभूत पतिदेव को देखकर शायद समय मेरे लिए वैधव्य दुख को ही लिखा है, भगवान ब्रह्मा शायद मेरे ललाट पर पतिदेव के वियोग में वैधव्य दुख को ही लिखा है, ऐसा वो सोचता है। मतलब पति का वियोग को तो कोई मतलब नववैधव्यम असत्य वेदन, नववैधव्यम इसी बहुत ही समीप समय में, मतलब अभी 2-3-4 मिनट भी नहीं हुए हैं पति का वियोग प्राप्त करके, उस बहुत घनिष्ठ दुख को प्राप्त की है, और वो भी असह्य वेदनायुतम, उस वेदना को कोई सह नहीं सकती पतिव्रता नारी, उस प्रकार की पति वियोग दुख को वो पाई है। एवं तत्र अर्थः भो तत्र शालिनी वृत्तम अनन्तरम, शालिनी वृत्तम वदतु भो। कुत्र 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 पठ्यते भो? गुरुः समे नम ससजा इति, गुरुः एकवचनमेव, ओके, दीर्घं वर्तते नैव, तत्र सः दोषः परिष्करणं नाम कतिचन, नाम मया कदाचित् यत्र दृष्टिपातः न कृतः, तत्र गुरुः समे एकवचनं, गुरुः नाम गुरुः इति नास्ति, ओके, सभरालोथ गुरुर्वियोगिनी, तत्र वस्तुतः तत्रापि वर्तते, नाम मम अत्र टङ्कणदोषः एव, ओके। तत्र वियोगिनी इति वृत्तस्य अर्थः पतिवियुक्ता काचन नारी। अनन्तरं तावत् पश्यामः शालिनी, शालिनी नाम शाल्र शोभने इति धातुः, शालते शालेते शालन्ते इति तत्र रूपाणि, शाल्र शोभने इति धातुः, शालिनी नाम अत्यन्तं शोभना, अत्यन्तं सुन्दरी काचन नारी इति तस्य अर्थः भो। किंचित किंचित परिभाषणं मा कुर्वन्तु भो, भवतां शब्दः न श्रूयेत। ओम शालिन्युक्तां तौ तगौ गोब्धिलोकैः, नाम शालिनी वृत्तं तत्र म त त ग ग इति एतैः गणैः युक्ता भवति। म इति पूर्णगुरुः गणः, त इति आदिलघुः गणः, ग इति गुरुवाचकः शब्दः, एवं म त त ग ग नाम अस्यापि वृत्तस्य प्रतिपादमपि कति अक्षराः भवन्ति? 11 अक्षराः भवन्ति। यतिस्थानं चतुर्थम् अक्षरम्, प्रति चतुर्थम् अक्षरं नाम प्रतिपादं चतुर्थ अक्षरे तावत् यतिः भवति, नाम पदभङ्गः भवति। तत्र एतदपि रघुवंशात् स्वीकृतं वृत्तं वर्तते।
रघुवंशात् अहं स्वीकृतवान् अस्मि अस्य उदाहरणश्लोकम्। तत्र नवमसर्गे, रघुवंशस्य नवमसर्गे महाराजः दशरथः तत्र स्वपराक्रमेण सर्वान् जनान् अथवा समस्तमपि साम्राज्यं स्ववशे कथं स्थापयति इति तत्र अयं भावः अस्मिन् श्लोके वर्तते। निर्घातोऽग्रैः कुञ्जलीनां जिघांसुः ज्यानिर्घोषैः क्षोभयामास सिंहान् नूनं तेषामभ्यसूयापरोऽभूत् वीर्योदग्रे राजशब्दे मृगेषु। नाम महाराजः दशरथः तत्र मृगराजः, मृगराजः इति कस्य नाम भवति भो? सिंहे मृगराजः इति पदं भवति। नाम पूरा साम्राज्य का राजा मेरे रहते हुए दूसरा कोई राजा कैसा हो सकता है? इसलिए मृगराज सिंहों के विषय में बहुत ही ईर्ष्या के भाव से दशरथ महाराज उनको संहार करने का काम कर रहा था। मतलब नाम तत्र मृगया यात्रायां चक्रवर्तिनाम् एतत् कार्यं भवति। ये तावत् पुण्यकर्मणां विघातकाः क्रूरजन्तवः भवन्ति तेषां तावत् ते किञ्चित् नियन्त्रणं कुर्वन्ति, संहारं कुर्वन्ति। सिंहाः अधिकतया नाम संख्यया अधिकाः सिंहाः भवन्ति चेत् तत्र सर्वत्र विद्रोहः भवति, बहु पीडा भवति जनानाम्। अतः तत्र नियन्त्रणार्थं एवं महाराजानां कर्तव्यम् एतत् भवति। तब तो महाराज का पराक्रम के विषय में यह श्लोक है। इस श्लोक में उदात्त अलंकार है। महाराज का पराक्रम का वैभव यहाँ वर्णित हुआ है। उदात्तः वस्तुनः सम्पत् इति यत् लक्षणमस्ति तदत्र। ओके, अतः सर्वाणि लक्षणानि नाम मा ता गग निर्घातोग्रैः कुञ्जलीनान् जिघांसुः इति भवन्तः तत्र निर्घातोग्रैः ज्यानिर्घोषैः नूनं तेषां वीर्योदग्रे इति प्रतिपादमपि चतुर्थाक्षरं यतिस्थानं वर्तते। एवं सर्वे गणाः क्रमेण एव सन्ति। एतत् वृत्तं समवृत्तमेव वर्तते, विषमवृत्तं नास्ति। केवलं भवतां पाठ्यक्रमे पुष्पिताग्र पुनः वियोगी एतद् वृत्तद्वयमेव अर्धसमवृत्तं वर्तते। एवं आर्य गीतिः एतत् विषमवृत्तानि भवन्ति। आर्य गीतिः औपच्छन्दसिकम् इत्यादि वृत्तानि। एवं वसन्ततिलका, शालिनी, मन्दाक्रान्ता, मालिनी, शार्दूल विक्रीडितं, तोटकं, पञ्चचामरम् एतानि सर्वाण्यपि वृत्तानि समवृत्तानि एव भवन्ति। प्रायशः काव्येषु वा अस्माकं काव्यवाङ्मये समवृत्तानामेव प्रयोगः अधिकतया दृश्यते। विषमवृत्तानाम् अर्धसमवृत्तानां प्रयोगः अल्पमात्रेण एव दृश्यते। अतः अत्र भवतां संशयः नास्ति खलु भो? पञ्चचामरम् अत्यन्तं स्तोत्रवाङ्मये प्रसिद्धं। लघुवर्णाः गुरुवर्णाः समानतया भवन्ति अस्मिन् वृत्ते। जरौ जरौ जगाविदं वदन्ति पञ्चचामरम्। जरौ जरौ नाम क्रमेण जर जर जग इति क्रमेण जर जर नाम जगणः रगणः जगणः रगणः जगणः गुरुवर्णः। एवं अत्र प्रतिपादं कति अक्षराणि भवन्ति महाशयाः? 16 अक्षराणि भवन्ति। प्रतिपादमपि 16 अक्षराणि भवन्ति। यतिस्थानं किमस्ति? अष्टमम् अक्षरं नाम अर्धपादे यतिस्थानम्। अतः तत्र महान आचार्यः अद्वैत वेदान्तस्य प्रतिष्ठापकः भगवान् शङ्करः स्वकीय स्तोत्रवाङ्मये बहुत्रापि
पञ्चचामरवृत्तस्य प्रयोगं कृतवान्। तत्र गणेश स्तुतिः इयं वर्तते। मुदाकरात्मोदकं सदा विमुक्तिसाधकं कराध कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम् इति क्रमेण तत्र एतत् भवति। एवं प्रसिद्धम् एकं स्तोत्रं शिवताण्डवस्तोत्रं जटाटवीगलज्जलप्रवाहपावितस्थले जलेवलम्ब्यलम्बितां भुजङ्गतु डमड्डमड्डमन्निनादवड्डमर्वयं चकार चण्डताण्डवं तनोतु नः शिवः शिवम् जटाकटाह संभ्रम भ्रमन्निलिम्प निर्झरी विलोल वीचि वल्लरी विराजमान मूर्धनि खगद् पट्टपावके किशोर चंद्रशेखरे रति प्रतिक्षणं मम धराधरेन्द्र नंदिनी विलास बंधु बंधुर पुरद्दिगंत संतति प्रमोदमान मानसे कृपा कटाक्ष धोरणी निरुद्ध दुर्धरापदि क्वचित् दिगंबरे मनो विनोद वेतु वस्तुनि इति एतत् स्तोत्रं पूर्णतया अपि पञ्चचामर वृत्त निबद्धं वर्तते। एवं बहूनि सुन्दर सुन्दराणि स्तोत्राणि अस्य वृत्तस्य वर्तन्ते, भवन्तः तत्र द्रष्टुं शक्नुवन्ति। एवं पञ्चचामर वृत्तस्य एतत् स्वरूपम्। कुत्रापि संशयः अस्ति अद्यतन वृत्तेषु? अस्य श्लोकस्य भावार्थः वा मुदा करात्तमोदकम् मुदा अत्यन्तम् आनन्देन करेण नाम हस्तेन तत्र मोदकं गृह्णाति। कः? गणेशः। सदा विमुक्तिसाधकं सर्वेषामपि भक्तानां मोक्षदायकः कः भवति? गणेशः। एवं कलाधरावतंसकं नाम शिरसि चन्द्रकलां कः धरति? गणेशः। नाम पिता यथा चन्द्रकलावतंसः वर्तते तथैव पुत्रः अपि चन्द्रकलावतंसः। अतः कलाधरावतंसकं विलासिलोकरक्षकं। ये तावत् विलासिनः जनाः भवन्ति। विलासिनः नाम भक्ताः इत्यर्थः। भक्तिशास्त्रे नाम भवन्तः पश्यन्ति चेत् तत्र भक्तिरसनिरूपकानि शास्त्रीयपुस्तकानि शास्त्रग्रन्थाः सन्ति। तत्र विलासः नाम भक्तिरिति वर्तते। अतः भक्तानां रक्षकः भवति गणेशः। एवं अनायकैकनायकः, जिसका कोई नायक नहीं है उसका नायक कौन है? गणेशः। विनाशिते भदैत्यकं गजासुरस्य संहारकः कः? इभ नाम इभः नाम गजः। गजः सः राक्षसः गजासुरः। तस्य संहर्ता नत अशुभ आशुनाशकं भक्तानां अशुभानां झटिति विनाशकः कः भवति? एवं नमामि तं विनायकं। विनायकं नाम विगतः नायकः। यह मतलब समस्त ब्रह्मांड का वो नायक है पर उसका कोई नेता नहीं है। इति एवं विगतः नायकः यः सः विनायकः तम् अहं नमामि इति तत्र अस्य श्लोकस्य अर्थः। एवं अनन्तर पुटमपि तावत् पञ्चचामरमिति पुष्पस्य एव पञ्चचामरं पुनः अन्यत् किमपि आगतं खलु वसन्ततिलकः पुष्पवाचक पदैः बहूनामपि वृत्तानां नामकरणं वर्तते भो। भवन्तः यदि तत्र छन्दो विचितिम् आचार्येण तद् भवन्तः पश्यन्ति चेत् तत्र ज्ञातुं शक्नुते। नाम छन्दशास्त्रम् अत्यन्तं प्रह्लादकं शास्त्रमिति कारणात् केवलं प्रकृत्याः यानि रमणीयानि वस्तूनि सन्ति तेषामेव वस्तूनां तावत् नामकरणं कृतं वर्तते।
नाम कदाचित् केचन विद्वांसः स्वकीय अपत्यानां नामानि तत्र वृत्तनामभिः कुर्वन्ति। नाम सुन्दराणि नामानि भवन्ति खलु भो, अतः एवम्। इतोपि भवतां कोऽपि संशयः नास्ति। अतः यदा इयं कक्षा अवसिता एवं भवतां सर्वेषामपि मङ्गलं भवतु। भवन्तः उत्तरोत्तर भवतां छात्रान् विदुषः कुर्वन्तु इति आशासया च अहं मदीयं वाचो युक्तिं तावत् उपसञ्जिहीर्षुरस्मि। तावत् भवतां सर्वेषां शं भवतु। आचार्येभ्यः सादरं धन्यवादाः। इदानीं अस्माकं भोजनावकाशः अस्ति, अतः भोजनानन्तरं पुनः सम्पूर्तिसमारोहः भविष्यति, तत्र अस्माभिः समयेन आगन्तव्यम्। आचार्येभ्यः पुनः हार्दः धन्यवादाः। किसी को कोई शंका हो तो पूछ सकते हैं, ऑनलाइन माध्यमेन अपि कश्चित् शङ्कते चेत् पृष्टव्यः। अस्तु, धन्यवादाः, प्रणामः।